प्रिय भक्तांनो, आज मी तुमच्यासाठी एक पवित्र संदेश घेऊन आलो आहे, जो तुमचं जीवन पूर्णपणे बदलू शकतो. या जगात प्रत्येक व्यक्ती सुख, समृद्धी आणि शांतीची इच्छा बाळगतो, परंतु कधी तुम्ही विचार केला आहे का की हे सगळं मिळवण्याचा एक सोपा आणि दिव्य मार्ग आहे? जो भक्त सत्य मनाने आणि विश्वासाने शनिदेवांच्या या मंत्राचा 108 वेळा जप करतो, त्याला आपल्या जीवनातील सर्व इच्छित गोष्टी प्राप्त होतात. हा मंत्र केवळ शब्द नाही, हा शनिदेवांच्या दिव्य शक्तीचा स्रोत आहे, जो तुम्हाला ब्रह्मांडाच्या अनंत ऊर्जेशी जोडतो. जेव्हा तुम्ही या मंत्राचा जप करता, तेव्हा तुमच्या जीवनातील सर्व अडथळे शनिदेवांच्या कृपेने दूर होतात. शत्रूंचा नाश होतो, आजारपण आणि कर्ज संपतं आणि तुमच्या घरात सुख शांतीचे स्थायी वास्तव्य होते. न्याय आणि कर्मफलाचे देवता शनिदेव स्वतः तिथे येतात जिथे श्रद्धेने हा मंत्र जपला जातो. भक्तांनो, लक्षात ठेवा, हा मंत्र केवळ भौतिक सुख समृद्धीच देत नाही, तर तुमच्या आत्म्यालाही शांती आणि संतुलन प्रदान करतो. जो भक्त याचा जप संपूर्ण श्रद्धा आणि प्रामाणिकतेने करतो, त्याच्या जीवनात कोणत्याही प्रकारची कमतरता राहत नाही. शनिदेवांच्या कृपेने त्याच्या सर्व समस्या दूर होतात. आजच या मंत्राचा जप सुरू करा. फक्त 108 वेळा श्रद्धेने हा मंत्र म्हणा आणि तुमच्या डोळ्यांसमोर तुमच्या जीवनात होणारे बदल पहा. श्री शनिदेवांचे आशीर्वाद नेहमी तुमच्या सोबत असतील. शनिदेवांच्या कृपेने तुमचं जीवन सुख, शांती आणि समृद्धीने भरून जाईल. आमच्या चॅनेलला सबस्क्राईब करायला विसरू नका. व्हिडिओला लाईक करा आणि कमेंटमध्ये जय शनिदेव नक्की लिहा. भक्तांनो, तुमचं हे छोटंसं पाऊल तुमच्या जीवनात मोठा बदल घडवून आणू शकतं. चला, या दिव्य मंत्राचा श्रवण करूया. जय शनिदेव. ॐ त्र्यम्बकं यजामहे सुगन्धिपुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतम्। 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 ॐ त्र्यम्बकं यजामहे। सुगन्धिपुष्टिवर्धनम्। उर्वारुकमिव बन्धनान् मृत्युर्मुक्षीयमामृतम्। ॐ त्र्यम्बकं यजामहे सुगन्धिपुष्टिवर्धनम्। उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतम्। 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 ॐ त्र्यम्बकं यजामहे सुगन्धिपुष्टिवर्धनम् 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 उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतम्। ॐ त्र्यम्बकं यजामहे सुगन्धिपुष्टिवर्धनम्। उर्वारुकमिव बन्धनान् मृत्युर्मुक्षीयमामृतम्। ॐ त्र्यम्बकं यजामहे सुगन्धिपुष्टिवर्धनम्। उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतम्। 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 ॐ त्र्यम्बकं यजामहे। सुगन्धिपुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतम्। ॐ त्र्यम्बकं यजामहे सुगन्धिपुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतम्। ॐ त्र्यम्बकं यजामहे सुगन्धिपुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतम्। ॐ त्र्यम्बकं यजामहे सुगन्धिपुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतम्।